నమస్కారం. నా పేరు కె వెంకటలక్ష్మి, కర్నూలు నుండి. ప్రణమ్య శిరసా దేవో పితామహ మహేశ్వరో నాట్యశాస్త్రం ప్రవక్ష్యామి బ్రహ్మణయానుదుదాహుతం దేవతానాం శిరస్తస్తు గురునామస్య సంస్థితః వక్షస్థశ్చైవ విప్రాణాం శేషేత్వనియమోద్భవేత్ విష్ణుశక్తి సముత్పన్నే చిత్రవర్ణే మహీతలే అనేకరत्नसम्पन्ने भूमिदेवी नमोऽस्तुते समुद्रवसने देवी पर्वतस्तनमण्डले नाट्यं करिष्ये भूदेवी पादघातं क्षमस्तवे कटीकर्णसमायात्रा कूर्परांशशिरस्तथा समुन्नतमुरश्चैव सौष्ठवं नाम तद्भवेत् प्रायेण करणे कार्यो वामो वक्षस्थितकरः चरणच्चानुगच्छापि दक्षिणस्तु भवेत्करः उद्घटितः समं चैव तदाग्रतलसञ्चरः अञ्चितः कुञ्चितः सूचीपादशोडप्रकीर्तितः कण्ठे नालम्भयेत् गीतं हस्तेन अर्थं प्रदर्शयेत् चक्षुभ्यां दर्शयेत् भावं पादाभ्यं तालम् आचरेत् चतुरश्रतिस्रमिश्रा खण्डसङ्कीर्णस्तथा पञ्चदा जातयः सरेतस्व रूपं निरूप्यते ध्रुवमच्यरूपकश्च जम्पे त्रिपुट एव च अटताल एकतालश्च सप्ततालप्रकीर्तितः शृङ्गारास्य करुणा रौद्रवीरभयानकः बीभत्साद्भुतशान्ताश्च नवनाट्ये रसस्मृता सभाकल्पतरुभाति वेदशाकोपशोभितः शास्त्रपुष्पसमाकीर्णो विद्वद्भ्रमरसंयुतः आङ्गिकं भुवनं यस्य वाचिकं सर्ववाङ्मयम् आहार्यं चन्द्रतारादि तं वन्देऽहं सात्विकं शिवं गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सुन्दरी चातिरर्शिना तथा वै परिवर्तिता प्रकम्पिता च भावाग्नि ज्ञेयग्रीवचतुर्विधा सहजपतितो क्षिप्ता चतुरारेचितत्तदा कुञ्चितेति षडे वात्रा भ्रूचतुर्यवतिक्रिया समं मुद्वाहितं माधो मुखं मालोलितं दुतं कम्पितं चापरावृत्तं मुक्षिप्तं परिवाहितं नवधा कथितं शीर्षं नाट्यशास्त्रविशारदैः समम् आलोकितं साचि प्रालोकितनिमीलिते उल्लोकितानुवृत्ते च तदा चैव अवलोकितम् इत्यष्टदृष्टिभेदः सुकीर्तितपूर्वसूरिभिः एवं पादस्य जङ्घाया ऊरो खट्वस्तथैव च समानकरणे चेष्टा च चारित्याभिधीयते समपादस्थिता वर्ता शकटास्या तथैव च अध्यर्थिका च शयति विच्यवाचा तथा परा येळका क्रीडिता बद्धा ऊरो धृता तदाडिता उत्स्यन्दिता च जनिता स्यन्दितश्चापस्यन्दिता समुस्तारितमत्तल्ली मत्तल्ली चापि षोडश अतिक्रान्ता अपक्रान्ता पार्श्वक्रान्ता तथैव च ऊर्ध्वजानुश्च सूची च तथा नो पुरपादिका ढोलापाद तदा क्षिप्ता विविधोदुद्धृतसंहिता विद्युत्प्रान्ता हैलत्रा च भुजङ्गत्रासि तत्तदा मृगप्लुप्ता च दण्डा च भ्रमरिचेति षोडश पताकत्रिपताकोर्धपताकः कर्तरीमुखः मयूरक्योर्धश्चन्द्रश्च प्यारलः शुकतुण्डकः मुष्टिश्च शिखराख्यश्च कपीतकटकामुखः सूची चन्द्रकला पद्मकोशकः सर्पशिरस्तथा मृगशीर्षकः सिंहमुखः काङ्गूलश्चल अलपद्मकः चतुरो भ्रमरश्चैव हंसास्यो हंसपक्षकः संदंशो मुकुलश्चैव ताम्रचूडकः त्रिशूलकः इत्य संयुक्तहस्ताना मष्टाविंशतिरीरितः
पताकस्त्रिपताकश्च तथा वै कर्तरी मुखः अर्धचन्द्रोऽप्यरालश्च शुकतुण्डस्तथैव च मुष्टिश्च शिखराख्यश्च कपीतकटकामुखः सूर्चाश्च पद्मकोशश्च तथा वै सर्पशीर्षकः मृगशीर्षो परोज्ञेयो हस्ताभिनयमूर्ध्रुभिः काङ्गूलश्चलपद्मश्च चतुरो भ्रमरस्तदा हंसास्यो हंसपक्षश्च संदंशो मुकुलस्तदा ऊर्णनाभः ताम्रचूडः चतुर्विंशादिमेकरः अञ्जलिश्च कपोतश्च कर्कटकस्वस्तिकस्तदा कटकावर्धमानश्च उत्सङ्गो निषीदस्तदा डोलः पुष्पपुटश्चैव तथा मकरमेव च गजदन्तो व्यवहितस्ता वर्धमानस्तदैव च एते तु संयुता हस्ता माया प्रोक्तस्त्रयोदश अञ्जलिश्च कपोतश्च कर्कटकस्वस्तिकस्तदा डोलाहस्ता पुष्पपुट उत्सङ्गशिवलिङ्गकः कटकावर्धनश्चैव कर्तरी स्वस्तिकस्तदा शकटः शङ्खचक्रौ च सम्पुटपाशकीलकौ मत्स्याकूर्मवराहश्च गरुडो नागबन्धकः कट्वाभिरुण्डकाख्यश्च अवहितस्तदैव च चतुर्विंशतिसङ्ख्यकः संयुक्तकदीतकरः चतुरश्रो तदो धृतो तथा तलमुखौ स्मृतौ स्वस्तिकौ विप्रकीर्णौ च अरालकटकामुखौ आवित्तवक्रसूचाश्चौ रेचितौ अर्धरेचितौ उत्तानुवञ्चितकौ चैव पल्लवौ च तदाकरौ नितम्भावापि विघ्नेयो केशबन्धौ तदैव च लताख्यौ चौ तदा प्रोक्तौ करिहस्तौ तदैव च पक्षवञ्चितकौ चैव पक्षप्रज्योत्मकौ तथा ज्ञेयो गरुडपक्षौ च दण्डपक्षौ तदैव च ऊर्ध्वमण्डलिनौ चैव पार्श्वमण्डलिनौ तथा ऊरोमण्डलिनौ चैव पार्श्वमण्डलिनौ तथा मुष्टिकस्वस्तिकश्चापि नलिनि पद्मकोशकौ अलपल्लवुल्बणौ चैव ललितौ वल्लितौ तथा चतुष्षष्टिकरा हेते नामतो विहिता मया यदा लक्षणमेतेषां कर्माणि च निबोधिता स्वाधीनपतिकश्चैव तथा वासकसज्जिका विरहत्खण्डिता च विप्रलब्ध च खण्डिता कलहन्तरितश्चैव तथा प्रोश्रिकभद्रुका तथा विसारिकश्चैव मष्टधा नायिका मतः सम्पत्कले विपत्कले यानामुञ्चति वल्लभं शिलार्जवगुणोपेता सा स्वीया परिकीर्तितः मुग्धमद्य प्रगल्भेति सेदा सा तु निगद्यते।